नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। अधुना श्लोकद्वयं यथा किं पठितमासीत् पूर्वं। श्रीवैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरश्शान्तनवं पुनरेवाभ्यभाषत इति प्रथमः श्लोकः। तद्विषये चर्चा कृता। पुनः किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमर्चन्तः प्राप्नुयुर्मानवाः शुभम् इति। एवं द्वितीयः तत्र श्लोकः। तत्र युधिष्ठिरस्य प्रश्नत्रयं समाप्तं। 3 प्रश्न समाप्त हो गए। तर्हि किमपि एकं भवितुमर्हति, कुछ एक हो सकता है देवता, कोई एक देवता हो सकता है इस दुनिया का। तर्हि सः कः इति। पुनः किं वाप्येकं परायणं, किं सर्वेषां कृते परमम् अयनं, किं सर्वेषाम् एकं परमम् अयनं, किम् एक परम मार्ग कौन सा है, परमद्वारः कः। अथवा पुनः स्तुवन्तः कं कमर्चन्तः प्राप्नुयुर्मानवाः शुभम्, कस्य स्तुत्या कस्य अर्चनेन मानवाः शुभं प्राप्नुयुः, मानव शुभ को पा सकते हैं इत्येवं तत्र प्रश्नत्रयं युधिष्ठिरेण कृतः भीष्मं प्रति। भीष्म को युधिष्ठिर ने ऐसा प्रश्नत्रय पूछा। अधुना अग्रिमः श्लोकः अस्ति। को धर्मः सर्वधर्माणां भवतः परमो मतः किञ्जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। अत्र प्रथमः अत्र श्लोकप्रश्नद्वयमस्ति। प्रथमं किमस्ति, को धर्मः सर्वधर्माणां भवतः परमो मतः इति अन्वयः कथं भवति वक्तुं शक्नुवन्ति वा? अन्वयः कः धर्मः? आं वदतु। वदतु भगिनि, वदतु। भवती वदतु। भवतः किं परमं मते सर्वधर्माणां को धर्मः परमो मतः। आं भवतः मतः परमम् अस्ति। भवतः भवतः परमं मते भवतः मतः को धर्म सर्वधर्माणां कः को धर्मः आम् इति भवतः परमः मतः कः इत्येवं प्रश्नः। भवतः परममतः को धर्मः सर्वधर्माणां धर्मः कः इति इत्युक्ते सभी धर्मों का धर्म कौन सा है, ऐसा तुम्हारा क्या मत है। एवं प्रश्नः अस्ति सामान्यार्थः। पुनः किं जपन् मुच्यते जन्तुः जन्म संसार बन्धनात्। किं जपन् किमस्ति क्रियापदं, क्रियापदः कः? जप हम्म, जपन् मुच्यते इति क्रियापदः नास्ति। मुच्यते मुच्यते, मुच्यते। कः मुच्यते? जन्तुः जन्तु मुच्यते। कस्मात् मुच्यते, किससे मुक्ति पाता है जंतु, कस्मात् मुच्यते? जन्म संसार बंधनात् जन्म बंधनात् संसार बंधनात् जंतुः मुच्यते। जंतुः जन्म संसार बंधनात् मुच्यते। तर्हि कथं मुच्यते? जपन् मुच्यते। जाप करते हुए जपन् मुच्यते। तत् किं, किं जपन् मुच्यते इति प्रश्नः। तर्हि किं जपन्, जन्तुः किं जपन् जन्म संसार बंधनात् मुच्यते। जंतु क्या जपते हुए इस जन्म संसार बंधन से मुक्ति पाता है। एवं सामान्य अर्थः श्लोकस्य। स्पष्टं वा? आम् आम्। तर्हि को धर्मः सर्वधर्माणाम् एवं प्रश्नं पृच्छति। धर्म इत्युक्ते पूर्वं किम् उक्तम् आसीत्? अभ्युदय निःश्रेयस
किं प्राप्त्यर्थं यद्वर्तते तत् इति धर्म। यथा तत्र किम् आसीत् पूर्वं, तत्र भाष्ये किमासीत्, धर्म इति शब्दस्य अर्थः अभ्युदय निःश्रेयसोत्पत्ति हेतुभूतान्। अभ्युदय निःश्रेयस उत्पत्ति भवितुम् एतत् कारणं भवति। अभ्युदय नाम श्रेयस, निःश्रेयः श्रेयः, अभ्युदय नाम ग्रोइंग, मतलब कुछ उदय हो जाना, कुछ पाने के लिए और कुछ श्रेयः प्राप्त्यर्थम यत् कारणं भवति तद्धर्म चोदनालक्षणम् इति। किमपि चोदनालक्षणम् इत्युक्ते प्रचोदना, तदर्थं प्रचोदनां ददाति, अथवा किमपि कार्यं, सत्यकथनम् इत्यादि भवति इति एकं तत्र धर्मविषये पूर्वं भाष्ये आगतमासीत्। पुनः गतदिने अपि किञ्चित् धर्म इति विषये किञ्चित् आरम्भे दृष्टवन्तः। धर्म इत्युक्ते यथा जिह्वायाः धर्मः सम्यक् अस्ति चेत् रसनं सम्यक् ग्राह्यते, शरीरस्य धर्मः सम्यक् अस्ति चेत् शरीरं स्वस्थं भवति, शरीरं सम्यक् कार्यं करोति। यथा शयनं कर्तुम् एकं कंडीशन यदि अस्ति, कंडीशन है तो तर्हि कंडीशन सम्यक् अस्ति तर्हि निद्रा आगच्छति। द्रष्टुं नेत्रस्य कंडीशन सम्यक् अस्ति, नेत्रधर्मः सम्यक् अस्ति, नेत्रधर्मः अस्ति तर्हि दृश्यते। जिह्वाधर्मः अस्ति तर्हि वचनं भवति। तर्हि त्वगिन्द्रियस्य धर्मः अत्र वर्तते तर्हि स्पर्शज्ञानं भवति। एवमेव कश्चन यन्त्रस्य धर्म यन्त्रे वर्तते तर्हि यन्त्रं कार्यं करोति, किमपि कार्यं करोति। यदि यन्त्रस्य धर्मः यन्त्रे नास्ति तर्हि कार्यमपि न करोति। पुनः प्रकाशस्य प्रकाशं दातुं तत्रापि कश्चन धर्मः, सूर्यस्य धर्मः सूर्ये वर्तते। एवं धर्मो विश्वस्य जगतः प्रतिष्ठा इति। धर्मः एव जगतः प्रतिष्ठा वर्तते इत्येवं सर्वम् अस्ति। तर्हि धर्मः इति एकं कंडीशन् इत्यपि स्वीकर्तुं शक्नुमः। उत्तम कंडीशन्, यथा एतत् शरीरम् उत्तम कंडीशन् मध्ये अस्ति इत्युक्ते धर्म, अत्र शरीरे धर्म अस्ति, शरीरधर्म संरक्षितं वर्तते इत्येवं। यदि शरीरे नाशः भवति तर्हि धर्महानिः जाता इत्येवं वक्तव्यम्। धर्महानिः अस्ति, धर्मः नास्ति तर्हि शरीरे नाशः भवति इति। यथा सर्वत्र किं धर्म अस्ति, धर्म अत्र नास्ति इति नास्ति। धर्म विना किमपि चलति इत्यपि नास्ति। तर्हि धर्मस्य विषये एवम् उक्तं, धर्मः इत्येतत् सर्वम् उक्तं। तर्हि को धर्मः सर्वधर्माणां? यथा जिह्वायाः धर्मः एकः अस्ति, नेत्रस्य धर्मः एकः अस्ति, मनुष्यस्य धर्मः एकः अस्ति, मनुष्यत्वं मनुष्यस्य धर्मः इत्येवं स्वीकुर्मः चेत् तर्हि तत् तेषां धर्मः कः, उन धर्मों का धर्म क्या है, एवं अर्थः। सर्वधर्माणां धर्मः कः इत्येवं। तर्हि एवम् अर्थं न कर्तव्यं यथा सभी सभी रिलीजियन का मेन रिलीजियन कौन सा है, एवं अत्र नास्ति। रिलीजियन इति मतं, किञ्चित् भिन्नं मतं, किन्तु धर्म इति आधारः, आधारभूतं धर्मः इत्येवं वक्तुं शक्यते। तर्हि जगतः कश्चन धर्मः वर्तते, पृथिव्याः धर्मः। यदि पृथिव्याः धर्मः नष्टं भवति तर्हि पृथिवी नष्टा भवति। तथैव अधर्म वृद्धौ तत्र नाशः भवति इत्येवं वयम् अवलोकयामः खलु। यथा धर्मसंस्थापनार्थाय सम्भवामि युगे युगे इति रीत्या अस्माकं शरीरे धर्म नष्टं भवति, किमपि पापकार्यं वयं कुर्मः तर्हि तस्य नाशः भवति इति। किं तत्र अस्ति खलु, किं परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय नाशाय सम्भवामि युगे युगे इति वदति। तर्हि युगे युगे इत्युक्ते त्रेतायुगे, द्वापरयुगे, कलियुगे एतावदेव नास्ति। अस्माकं शरीरे अपि तत्र सत्त्वयुग, तत्र सत्ययुग,
त्रेतायुग द्वापरयुग कलियुग इति चलति। प्रतिनित्यं चलति एवमपि। किन्तु प्रति अस्माकं जीवनपर्यन्तम् एतत् सर्वं चलति। सत्ययुग त्रेतायुग द्वापरयुग कलियुग इत्येवं। सत्त्वगुणम् अधिकः अस्ति चेत् तत्र सत्त्वयुगः अस्ति। किञ्चित् सत्त्वगुण-रजोगुणयुक्तं किमपि सन्दर्भः अस्ति चेत् तत्र त्रेतायुगः वर्तते। पुनः राष्ट्रेऽपि यथा एतद् भवति खलु, कश्चन उत्तमराजा अस्ति इति चिन्तयन्तु एकस्मिन् राज्ये। तत्र सः सम्पूर्णजगत् कलियुगे वर्तते, किन्तु कश्चन उत्तमराजा तस्मिन् क्षेत्रे सत्ययुगम् आनेतुं शक्नोति। उस क्षेत्र में सत्ययुग को ला सकता है। तर्हि एतत् तदपि एतत् किमर्थम् उक्तवान् युगस्य विषये? धर्मः धर्मनाशः धर्मसंस्थापनार्थाय युगे युगे सम्भवामि इति अस्ति खलु। तर्हि श्रीकृष्णः तत्र यत्र दण्डनीयं तत्र दण्डकं पापानि सन्ति तस्य परिहारार्थं बहवः तत्र अस्माकं शरीरं रोगरूपेण अथवा केनापि रूपेण स्वयमेव ईश्वरः तत्र आगच्छति इत्येव तत् स्वीकर्तव्यमस्ति। तर्हि धर्म इत्युक्ते स्थितिः इति कश्चन, कोई एक स्थिति, अच्छा स्थिति। पुनः अभ्युदय निःश्रेयसोत्पत्ति हेतुभूत चोदनलक्षण एवं धर्म इति किमपि कार्यात्मकं क्रियात्मकं किमपि इति। तर्हि सत्यकथनम् एतद् धर्म किमर्थं, यथा अस्माकं मानवधर्मं रक्षितुं सहकरोति सत्यकथनं। सत्यकथनेन मानवधर्म रक्ष्यते। तर्हि एवं तदपि धर्म। तत्र धर्मप्राप्त्यर्थं यत्किमपि सहकारं ददाति तत्सर्वं धर्म इत्येवम् अस्ति। तर्हि धर्माः बहवः सन्ति खलु, मनुष्यधर्म, प्राणिधर्म, स्त्रीधर्म, पुरुषधर्म, पशुधर्म, पुनः किं किम् अस्ति, वृक्षधर्म, एवं बहवः धर्माः सन्ति। तर्हि एतादृशेषु तत्र एतादृशानां सर्वधर्माणां कः परमः धर्मः, इन सभी का परम धर्म कौन सा है, तेषां सर्वेषाम् आधारः कः? यथा उदाहरणार्थं मम हस्तस्य कश्चन धर्मः अस्ति, मम पादस्य कश्चन धर्मः अस्ति, किन्तु पादः स्वतन्त्रः नास्ति, पादस्य कश्चन नियन्ता तत्र अस्ति। वयं किं वदामः, अहं पादं चालयामि, अहं हस्तम् उन्नयामि, अहं नेत्रेण पश्यामि, इत्येवं वयं वदामः खलु। तर्हि नेत्रस्य धर्मः कथं रक्षितः अस्ति? कश्चन जीवः अन्तः अस्ति खलु, अतः नेत्रस्य धर्मः रक्ष्यते। जीवः अस्ति, पादस्यापि धर्मः तथैव रक्षितः भवति। एवं इत्युक्ते कश्चन आधारः अस्ति, आधारस्यापि कश्चन आधारः भवति खलु। यथा अहं कुत्र अस्मि, मम गृहमस्ति एतत्, एतद् गृहं किञ्चित् नगरे अस्ति, एतत् नगरम् एकस्मिन् राष्ट्रे अस्ति, एतत् राष्ट्रस्य आधारः एषा पृथिवी अस्ति, पृथिव्याः आधारः एषः ब्रह्माण्डः अस्ति, ब्रह्माण्डस्य आधारः, एवं सर्वेषां कश्चन धर्मः भवति, कश्चन कण्डिशन् भवति इति। सम्पूर्णस्य सर्वं यत्किमपि अस्ति जगति तत्र सर्वेषां कश्चन कश्चन धर्मः, प्रत्येकः धर्मः वर्तते। यथा शिशुधर्मः, पतिधर्मः, पत्नीधर्मः, ज्येष्ठधर्मः, कनिष्ठधर्मः इत्येवं। यथा कनिष्ठस्य धर्मः भवति ज्येष्ठानां प्रणामः पुनः सत्कारः, ज्येष्ठानां धर्मः भवति कनिष्ठेभ्यः बोधनं पुनः दया करुणा इत्यादि। एतत् ज्येष्ठानां धर्मः। कनिष्ठानां धर्मः एकः भवति, अथवा गुरोः धर्मः भवति शिष्येभ्यः पाठनं, शिष्यस्य धर्मः भवति एवं। तथा भिन्नं भिन्नं धर्मभेदः बहु अस्ति। यथा
तर्हि सर्वधर्माणां धर्मः कः इत्येवं प्रश्नः सः पृच्छति। अवगतं वा सर्वधर्माणां धर्मः कः इति शब्दस्य अर्थः? आम्। को धर्मः सर्वधर्माणां भवतः परमो मतः। भवतः मतः कः? भवतः परमः मतः कः इति। तर्हि भाष्यं किमस्ति एतद्विषये? को धर्मः पूर्वोक्त लक्षणः, पहले जो लक्षण कहा गया है धर्म का, वैसे धर्म। को धर्मः सर्वधर्माणां सर्वेषां धर्माणां मध्ये भवतः प्रकृष्टः मतः। सभी धर्मों के बीच में कौन सा धर्म है? भवतः मतः प्रकृष्टः, मतः कः? अभिप्रेतः कः? मतः अभिप्रेतः इति पंचमः प्रश्नः, पांचवा प्रश्न। ओहो, तर्हि पूर्वं कः कः प्रश्नः? एकं किमेकं दैवतं, किं वापि एकं परायणम् इति प्रश्नद्वयं। कं स्तुवन्तः मानवाः शुभं प्राप्नुयुः, कम् अर्चन्तः मानवाः शुभं प्राप्नुयुः इति चत्वारि प्रश्नाः समाप्ताः। अधुना पञ्चमः प्रश्नः, को धर्मः सर्वधर्माणां भवतः भवतः परमो मतः इति। तर्हि अग्रे किमस्ति? धर्माणाम् इति का विभक्ति अस्ति? धर्माणाम् इति षष्ठी विभक्ति। धर्मों का धर्म कौन सा है? यथा मनुष्य का धर्म क्या है? मनुष्य का धर्म ये है, ये है, ये है एवं वदामः। मनुष्यस्य धर्मः एवम् अस्ति। पुनः यथा मनुष्याणां धर्मः भवति प्राणी संरक्षा, प्रकृति संरक्षा इत्यादि मनुष्याणां धर्मः। यदि धर्मः अस्ति तर्हि स्थितिः भवति, यदि धर्मः नास्ति तर्हि नाशः भवति। धर्महानिः नाशः इत्येवम् अत्र अस्ति नियमः प्रकृतेः। परमात्मनः नियमः अस्ति, परमात्मा का ही नियमः। तर्हि तथैव सर्वधर्माः कथं केन तिष्ठन्ति, किसके द्वारा वो स्थिति में है? सारे धर्मों का धर्म कौन सा है एवं प्रश्न। तर्हि किमस्ति वयं जानीमः वा? सर्वधर्माणां धर्मः कः इति वयं न जानीमः। अतः युधिष्ठिरः पृच्छति भीष्मं प्रति, वयमपि ज्ञास्यामः इति। व्यासः लिखति एतत् अध्ययनं कुर्वन्तु इति। किं जपन् मुच्यते जन्तुः जन्म संसार बन्धनात्। किं जपन् मुच्यते? जन्तुः जन्म संसार बन्धनात् किं जपन् मुच्यते? जन्तु जन्म संसार बंधन से। तर्हि अत्र मुच्यते इति शब्दं, तत्र क्रियापदं वर्तते खलु। तर्हि मुच्यते मुक्तिं प्राप्नोति। मुक्तिं प्राप्तव्यं चेत् बन्धने भवितव्यं। बन्धने अस्ति चेदेव मुक्तिः भवति खलु। आम्। तर्हि बन्धनम् अस्ति वा इति प्रश्नः अस्माकम्। अथवा जन्तुः मुच्यते इति अस्ति, जन्तुः मुच्यते, तर्हि जन्तुः बन्धने अस्ति वा, किसी बंधन में है क्या? किमर्थं जन्तु एवं शब्दस्य प्रयोगः अस्ति अत्र? तत्र अनेन जन्तुशब्देन जपार्चनस्तवनादिषु यथा योग्यं सर्वप्राणीनाम् अधिकारः सूचयति इति अत्र अस्ति। यथा यथा योग्यता, उनके उनके योग्यता के अनुसार सभी प्राणियों का जपन स्तवन अर्चना में उनके उनके योग्यता के अनुसार अधिकार होता है एवं। ज्ञातं वा? तत्तु ज्ञातम्। हाँ, इत्युक्ते जन्तुशब्दस्य जन्तु इति जन्तु शब्दं वयं पश्यामः। जन्तु इति शब्दस्य कः अर्थः? इत्युक्ते मानव सहित सर्वप्राणी पशु हाँ, पक्षी सर्वेपि प्राणी कीट पशु पक्षी। जन्तु इति शब्दस्य अर्थः किं भवति? हम्म, जन्तु हम्म, एकं क्षणम्, अत्र अहम् अप्लिकेशन् मध्ये पश्यन् अस्मि, अत्र अड्वर्टैस्मेण्ट् आगच्छति।
एवमेव समयहरणं भवति। जन्तु इत्युक्ते लघुत्तम जीव एवम् अस्ति वा? लघुत्तम जीव अपि जन्तुः तस्य इत्युक्ते नाशः। जायते उद्भवति इति जन्तुः, जायते इति जन्तुः, हाँ उत्पन्न होता है। हाँ तर्हि हाँ। यद्यद् सर्व जायते तत्सर्वं जन्तुः इति चिन्तयामः। आम् आम्। जन किमि प्राणी इत्यपि अर्थः। प्राणी जायते इति जन्तुः, तत्र प्राणिन् चेतन, तत्र जनुर्जनन जन्मानि जनिरुत्पत्तिरुद्भवः प्राणी तु चेतनो जन्मी जन्तुजन्युशरीरिणः इत्येवम् अमरकोशः अस्ति। प्राणी तु चेतनो जन्मी जन्तुजन्युशरीरिणः इति। यथा जन्तुशब्दस्य पर्यायवाचि शब्दानि प्राणिन् इति, प्राणी प्राणवान् इति जन्तुः, चेतन इत्यपि अर्थः अस्ति जन्तु इति। जन्मिन्, जन्मिन् इत्युक्ते जन्मी, जन्मी जन्म अस्य अस्ति इति। जन्तुः, जन्युः, शरीरिन् इत्येवम् अर्थाः सन्ति। यथा सर्वभूता सर्वभूतानि प्रमुच्यते इत्येवम् तत् आगच्छति खलु। आत्मशब्द समानं वा? आत्मशब्दसमानं नास्ति अत्र। जन्तुः इत्युक्ते जन्म यत् प्राप्नोति सः जन्तुः इति। शरीरिन्, न न शरीरवान् इति। मूलधातु इति अहं पृच्छामि। मूलधातु योगिन् आत्मा तत्र ओह्, किम् आत्मन् इति शब्दस्य हा समानं भवति इति। हा योगिन् आत्मा शरीरिन् इति। तद् तादृश तर्हि एव वा? तादृश एव अस्ति वा नो चेत् अन्य? तादृशमेव अस्तु। जन् इत्युक्ते तत्र जन्म प्राप्नोति, जन्म अस्ति इति जन्तुः। तर्हि यद्यद् जन्म प्राप्नोति तस्य सर्वेषां बन्धनम् अस्ति वा इति प्रश्नः। हम्म। बन्धनम् अस्ति अतः जन्म प्राप्नोति खलु। बन्धनम् अस्ति, अतः जन्मानन्तरं किं सर्वं कर्तुं शक्नोति वा सः? जन्म कुत्रापि एकत्र प्राप्नोति, पुनः तस्य शरीरस्य कृते किञ्चित् किं कश्चन कीटः अस्ति चेदपि युद्धं करोति स्वस्य अस्तित्वस्य संरक्षणार्थं। बहु श्रमः करोति, गृहं निर्माति, तत्र मित्राणि, तत्र मित्रैः साकं किमपि अत्र तत्र अटति, आहारान्वेषणं करोति, आहारं खादति। कश्चन कश्चन सूक्ष्मकीटः वा भवतु, सोऽपि श्रमः करोति। तस्यापि अत्यन्तः सूक्ष्मः कीटः तत्र आहारान्वेषणं करोति। अत्यन्तः महान् राक्षसः अस्ति, तस्य सर्वेषां नियन्त्रणम् अस्ति, तथापि सोऽपि किमपि किमपि इच्छति, सः सङ्ग्रहणं करोति। इत्येवम् अस्ति, प्राप्तव्यं बहु अस्ति इत्येतदपि अस्ति। पुनः मरणमपि एतावत् सर्वं कृत्वा मरणमपि अवश्यं प्राप्यते। मरणं प्राप्यते चेत् पुनः जन्म अपि अवश्यं प्राप्यते। यथा अस्माकं पूर्वजन्म विना एतत् जन्म सम्भवितुमेव नार्हति। एतत्तु किम् अस्माभिः चिन्तनीयं। पूर्वजन्म इत्युक्ते एतज्जन्मनः कारणं पूर्वजन्मम् इति चिन्तनीयम्। तर्हि एतज्जन्म किमर्थं जायते इति वैज्ञानिकेभ्यः, यथा पूर्वजन्मं ते तत्र पूर्णतया अस्ति इति न वदन्ति, किंतु तत्र भवितुम अर्हति इति वदन्ति वैज्ञानिकाः। हो सकता है, लेकिन है ऐसा नहीं। किंतु अधुना वयं जन्म जातम् इति सत्यमस्ति वा इति चिन्तयामः चेत् अस्तु, जन्म जातम् इति अस्माकम् अनुभवे सत्यमस्ति, अनुभव में सत्य है। एवं वक्तुं शक्यते वा? जन्म जातम् इति सत्यमस्ति इति कथनापेक्षया अस्माकम् अनुभवे सत्यमस्ति इति कथनं सम्यक् भवति वा? हम्म। आम्। तर्हि तर्हि अस्माकम् अनुभवे जन्म जातम् इति सत्यमस्ति, तर्हि एषः अनुभवः, जन्म जातम् इति अनुभवः कथं भवति? किमपि कारणमस्ति वा इति प्रश्नः।
कारणमस्ति वा? तर्हि वैज्ञानिकाः वदन्ति कारणं विना किमपि कार्यं न भवति इति। कारणं विना किमपि कार्यं न भवति, कारण के बिना कुछ भी कार्य नहीं होता है। तर्हि किं कारणमस्ति एतस्य जन्म अहं प्राप्तवान् इति अनुभवस्य किं कारणमस्ति? किमपि कारणं भवति इदं वा? आम् सत्यम्। तर्हि तत् किमपि भवतु, वयं न जानीमः तत् स्वरूपं किमस्ति इति। तत् कारणं पूर्वजन्म इत्येवम् अस्माकं किं ऋषिमुनयः तत्र वदन्ति। यथा कश्चन धेनुः अथवा कश्चन शुनकः यदा आगच्छति, आहारः यदा खादितव्यम् इति संस्कारः कुतः आगतः? आहारः खादितव्यम् इति यथा जेनेटिक्स् मध्ये एवम् आसीत्, तर्हि पूर्वमेव आसीत् तस्य जन्म इत्युक्ते पुनः जन्म प्राप्तमस्ति एतत्। यथा विविधक्षेत्रे तत्र तस्य अस्तित्वम् आसीत् इति वयं चिन्तयामः। तत्र जन्म कथं भवति, जीवः कुत्र कुत्र भ्रमति, कुत्र कुत्र अटति इत्यादि विषये अ, बहु उपनिषत्सु वर्तते इति वयं बृहदारण्यकोपनिषदि पुनः विविधेषु उपनिषत्सु, विविधासु उपनिषत्सु एतत् सर्वं वर्तते इति तु निश्चितम्। सम्यक् रूपेण वर्णितमस्ति जीवः कथम् आगच्छति इत्यादि। किन्तु वयं न जानीमः खलु स्वरूपं किं भवति। किन्तु एतावत् वदामः, अस्य जन्मनः कारणं कश्चन कारणं किमपि भवति, अवश्यं भवति। तत् पूर्वजन्म इति उच्यते। यथा जन्म भवति निरन्तरं, मरणं भवति निरन्तरं। अधुनापि किञ्चित् मरणं जायमानम् अस्ति किमपि शरीरे, केचन पदार्थाः, पुनः एकं दिनं शरीरं नष्टं भवति। एवं तत्र जन्म मरण इत्येतत् सर्वम् अस्ति। तर्हि एतस्मिन् चक्रे एतस्य आदिः नास्ति, अन्त्यं नास्ति, चलति सर्वदा। तर्हि इतः मुक्तिः कथम् इति प्रश्नः अस्ति चेत्, यथा चक्रवत् भ्रमणम्, एकस्मिन् चक्रे एव भ्रमणं कुर्वन्तः सन्ति, किन्तु तस्मात् चक्रात् बहिः आगमनं कष्टमस्ति, कथम् इति न ज्ञायते। किन्तु चक्रे भ्रमति, यथा उदाहरणार्थं किमपि स्वीकर्तव्यम्। अस्तु, न जानामि किमपि उदाहरणं लभ्यते, चिन्तयामः एतत् मनसि संस्थाप्य। चक्रवत् एकत्रैव भ्रमणं भवति, बहिः कथम् आगन्तव्यम् इति न ज्ञायते। यथा कश्चन प्राणी इत्येव चिन्तयामः। तत्र यथा जिग्जाग् एतद् भवति खलु, तादृशमपि चिन्तयामः। एकस्मिन् चक्रे एव भ्रमणं, पुनः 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 भ्रमणं भवति। कश्चन मार्गः अस्ति ततः बहिः आगन्तुं, किन्तु यदि सः मार्गः न अनुसरामः, तं मार्गं न अनुसरामः, पुनः पुनः तत्रैव भ्रमणं कर्तुं शक्नुमः इति, तथा अस्ति। तर्हि एतत् सर्वम् अहं किं वदामि इति मम प्रश्नः भवति। अस्तु, किमपि कारणमस्ति, तत् पूर्वजन्म इति, तत् कारणं पूर्वजन्म इति वदन्ति। तस्य स्वरूपं किं? पूर्वजन्म इत्युक्ते यथा अहं कथं तत् जन्म इत्यादि विषये स्वरूपं किं वयं न जानीमः। किमपि कारणमस्ति, तत् कारणं पूर्वजन्म इति। पुनः अस्मिन् मरणानन्तरं यत्किमपि एतावत्पर्यन्तं कृतं तत्सर्वं नष्टं भवति वा इति चेत् नास्ति। किमपि कार्यं जातं, तस्य परिणामः अपि भवति इति वैज्ञानिकाः वदन्ति। कुछ कार्य हुआ है तो उसका परिणाम भी कुछ होता है। तर्हि अधुना वयं चिन्तनं कुर्वन्तः स्मः किमपि, तर्हि तस्यापि कश्चन परिणामः भवति। तर्हि जन्म पुनर्जन्म इत्येवं वयं तत् पुनर्जन्म इति वदामः। तस्य परिणामम्, अस्य जन्मनः परिणामः पुनर्जन्म इति। तर्हि कारणं पूर्वजन्म, अस्य जन्मनः परिणामः पुनर्जन्म इति। तर्हि
एतस्मात् जन्म संसार, संसार इति शब्दस्य अर्थः सम्यक् सरति इति संसारः। सरति इत्युक्ते चलति, सम्यक् चलति। जन्म संसार इत्युक्ते जन्मस्य संसारः, जन्म चलनम् इत्युक्ते जन्म मरण जन्म मरण जन्म मरण इत्येवं सारः। ऐसे मतलब ऐसे चलते रहना, सम्यक सम्यक सरति इति संसारः, सम्यक चलति इति, अच्छे रूप से जन्म मरणों में ही चलते रहना। एतादृशं बंधनं, जन्म संसार बंधनं। तर्हि तत्र वदन्ति किम् आद्यं कर्तव्यम् इति। पहले क्या करना है, यथा संसार तत्र किं सागर तत्र परिच्छेदः, संसार का जो चक्र है उससे मुक्त पाना ही पहला आद्य कर्तव्य है, वो ही करना है। तदेव किं भगवन् किम् उपादेयम् इति प्रश्नः भवति। तर्हि तस्य उत्तरं भवति गुरुवचनं। हेयमपि च किम् अकार्यं, मतलब त्याग क्या करना है, अकार्य को छोड़ना है। पुनः हेयमपि च किम् अकार्यं, को गुरुः अधिगततत्त्वः शिष्यहिताय उद्यतः सततम् इति एवं भवति। अग्रे कश्चन प्रश्नः अस्ति, विस्मृतवान्। तर्हि भगवान् आद्यं किं कर्तव्यम् इति चेत् संसार बन्धनात् तत्र विमुक्तिः, तत्र बहिः आगमनमेव प्रथमं कर्तव्यं भवति इति अस्ति। अस्तु, एतस्मात् मुक्तिः, जो इसका परिणाम है वो भी रहेगा, इसका जो कारण है वो भी है। तर्हि जन्म अधुना प्राप्तम्, अत्र किमपि कारणमस्ति, मरणानन्तरमपि तत् कारणम्, एतत् जन्म, जन्मनः परिणामः कश्चन न भवति इति कथं वदन्ति। इस जन्म का परिणाम कुछ नहीं होगा, ऐसा क्यों कैसे कह सकते हैं। तर्हि किञ्चित् कारणं भवति खलु। तर्हि जन्म संसार बंधनम् इति अस्ति, तस्मात् मुक्तिः अपेक्षते, उससे मुक्ति चाहिए। तर्हि कथं प्राप्यते इत्युक्ते किं जपन्, जपन् मुक्तिः प्राप्यते, जप करते हुए मुक्ति पाते हैं। तर्हि किं जपन् मुच्यते, किं जपन् इत्युक्ते यथा मह्यं मुक्तिः भवतु मुक्तिः भवतु मुक्तिः भवतु इति जपं करोति चेत् मुक्तिः प्राप्यते वा, अथवा अहं किं किमपि वैभोगं सम्यक् यावत् जीवनं सम्पूर्णजीवनं सम्यक् रूपेण अच्छे तरीके से यत्किमपि भोग्यपदार्थाः सन्ति तेषां भोगं करोमि, तर्हि परमानन्दः तेन प्राप्यते, तर्हि ततः मुक्तिः भवति। यथा सर्वं भोगं कृतं खलु इति एवं भवति, सब कुछ भोग लिया मैंने, तर्हि मुक्तिः तदा भवति। यथा मम उत्तमं गृहं प्राप्यते चेत् सर्वबन्धनात् मुक्तिः भवति इत्येवं, यथा स्वतन्त्रः भवामि इत्येवं प्रश्न उत्तरमागच्छति। उत्तमं गृहं, उत्तमः परिवारः इत्यादि भवति चेत् कश्चन मुक्तिः प्राप्यते, संसारबन्धनात् मुक्तिः भवति इत्येवं चिन्तनं भवति। तर्हि तस्य जपं कुर्मः वयं, गृहं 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 सम्पूर्णं दिनं गृहं, गृहार्थं धनम् अपेक्षते। ओ धनमेव सर्वेषाम् आधारः, धन एव धर्मः इति एवम् अपि जनाः चिन्तयितुं शक्नुवन्ति। तर्हि धनं धनं धनम् इति उच्यते चेदपि तर्हि ततः मुक्तिः प्राप्यते वा, धन इति जपं कुर्मः। जप इति शब्दस्य कः अर्थः? निरन्तर किमपि इच्छा करणीयं। जप, यथा जपपुष्प इत्यपि वदन्ति किमपि। एकं जप हृदुच्चारणे वाची इति एवम् अस्ति। हृदि उच्चारणं, हृदय में उच्चारण करना ही जप है। यथा जप हृदुच्चारणे वाची, हृदुच्चारणे वाची जप इति कविकल्पद्रुमः इत्येवमस्ति। तत्र जप इति अमरकोशे समानार्थकशब्दाः स्वाध्यायः जपः इत्येवं द्वयमस्ति। स्वाध्यायस्याज्जपस् जपस्
नित्याभीषवः सवनं च सा इत्युक्ते स्वाध्यायः जपः स जपः इति। जपः यथा वयं धनम् इति चिन्तयन्ति तर्हि यदा यदा दुःखम् आगच्छति तदा तदा धनस्य स्मरणम् आगच्छति खलु। अय्यो धनं नास्ति धनं नास्ति धनं नास्ति, धनम् आवश्यकं धनम् आवश्यकं धनम् आवश्यकम् इति धनस्य जपः भवति। जनाः कुर्वन्ति खलु धनस्य जपं, धनम् आवश्यकम् आवश्यकम्। पुनः किमपि वस्तु नास्ति, सद्वस्तु नास्ति उपयोक्तुं जीवने, तर्हि सः दुःखमस्ति, तर्हि तद्वस्तु अपेक्षते वस्तु अपेक्षते वस्तु अपेक्षते इति जपं भवति। तेन जपेन वारं वारं मनसा हृदि जपः यदा भवति तर्हि तद्वस्तु प्राप्त्यर्थं कश्चन पूर्व सिद्धता भवति। अवश्यं तद्वस्तु प्राप्यते जपनेन, धनमपि प्राप्यते वस्तु अपि प्राप्यते। तादृशं पुनः किमपि धनस्य इच्छा अस्ति, किमपि तत् धनं कथं प्राप्तव्यम् इति ज्ञानं नास्ति, धन को कैसे पाना है ये ज्ञान नहीं है, तर्हि वयं किं कुर्मः, तर्हि धनं प्राप्तुं कः मार्गः, धनं प्राप्तुं कः मार्गः इति मार्गस्य जपं कुर्मः, तर्हि मार्गः प्राप्यते। एवं वयं किं कस्य जपं कुर्मः तत् प्राप्यते इति तु जगति सिद्धमस्ति। जनाः यत् हृदि चिन्तयन्ति तदेव पुरतः प्राप्नुवन्ति इत्येतत् सिद्धमेव अस्ति। तर्हि किं जपन् संसारबन्धनात् मुच्यते इत्युक्ते संसारबन्धनात् मुक्तिं प्राप्तुं कस्य जपं कर्तव्यम् इत्येवं प्रश्नः। तर्हि स्पष्टमस्ति खलु। तर्हि अधुना एषः श्लोकः भवतु। अग्रिमः श्लोकः तत्र अत्र किं भाष्यं, किं जपन् किं जप्यं जपन् उच्चुंषु मानसलक्षणं, यथा जपः त्रिविधं भवति, यथा उच्चजपः, मानसिकः जपः, उपांशु जपः इति त्रिविधः जपः भवति। तर्हि प्रथमं भवति उच्चजपः। उच्चजपः इत्युक्ते उच्चैः कथनं, यथा उदाहरणार्थं कश्चन धनस्य अत्र न वक्तव्यं, यथा कश्चन देवः अस्ति, कः एकः देवः, कस्य जपं कर्तव्यम् इति, तर्हि उच्चजपः इत्युक्ते उच्चैः राम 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 इति एवम् उच्चजपः। उपांशुजपः इत्युक्ते केवलं वयमेव श्रोतुं शक्नुमः तादृशः जपः, राम राम इत्येवं मन्दम्, अत्यन्तं मन्दम्, अथवा केवलं मुखस्य भ्रमणं भवति, तत् उपांशु जपः। मानसं जपः इत्युक्ते बहिः किमपि कापि क्रिया एव नास्ति, किन्तु मनसि जपः चलति, बहिः मुखे अपि क्रिया नास्ति, जिह्वायामपि किमपि नास्ति, मनसा जपः चलति, तर्हि मानसा जपः। एतादृशम् उच्च उपांशु मानसालक्षणं जपं कुर्वन् जन्तुः जननधर्मा, जन्तु इति शब्दस्य अर्थः जननधर्मा, जननधर्मः यस्य वर्तते तादृशः। अनेन जन्तुशब्देन जपार्चनस्तवनादिषु, जप अर्चन स्तवन इत्यादिषु यथा योग्यं सर्वप्राणीनाम अधिकारः, सभी प्राणी ये जपन अर्चना स्तवन कर सकते हैं उनके योग्यता के अनुसार, एवं अधिकारः सर्वेषाम् अधिकारः अस्ति, अधिकार है ऐसा सूचना देते। तर्हि जन्म संसार बंधनात्, जन्म इत्युक्ते अज्ञान विजृंभित अनाम विद्या कार्याणाम् उपलक्षणम् इत्येवं जन्म इति शब्दस्य अर्थम् अत्र उक्तं। तद्विषये श्वः पश्यामः। संसारो अविद्या, संसारः नाम अविद्या, अज्ञानमेव संसारः। तर्हि ताभ्याम जन्म संसाराभ्याम यद बंधनम, उन दोनों का जो बंधन है, तस्मात् मुच्यते मुक्तो भविष्यति इति षष्ठः प्रश्नः। मुच्यते जन्म संसार बंधनादिति इदम् उपलक्षणम् इतरेषां फलानामपि एतद् ग्रहणं मोक्षस्य
प्रधान्यख्यापनार्थं तेषां फलानामपि। अस्तु, अग्रिमं प्रश्नं श्वः पश्यामः किं भवति इति। अधुना एतत् स्पष्टमिति चिन्तयामि। समापयामि वा? कृष्णार्पणमस्तु। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। श्रीकृष्णार्पणमस्तु।